नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठों में हमने आत्मनेपदी धातुओं के लोट लकार एवं विधि लिंग लकार के रूपों का अभ्यास किया। आइए अब हम उभयपदी धातुओं की जानकारी प्राप्त करते हैं। नमस्कारः। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषामत्र हार्दं स्वागतम्। पूर्वतन पाठे वयम् आत्मनेपदी धातूनां प्रयोगान् ज्ञातवन्तः, तेषां रूपाणि अपि ज्ञातवन्तः एव। इदानीं वयं पूर्वपठितेषु धातुषु आत्मनेपद प्रयोगे विधिङ्लकारस्य लोट्लकारस्य च अभ्यासं किञ्चित् कुर्मः, तस्य अनुस्मारणं किञ्चित् इदानीं कुर्मः। इदानीं वयं पूर्वपठितानाम् आत्मनेपदी धातूनां लकारद्वयस्य अभ्यासं कुर्मः। विशिष्य तत्र लकारद्वये तन्नाम विधिङ्लकारे लोट्लकारे च कथं प्रयोगः भवन्ति किञ्चित् स्मरामः। उदाहरणं यथा छात्रेषु दुर्भावनाः क्षीयन्ताम्, निस्वार्थभावनया भगवन्तं सेवन्ताम् इत्यादि वाक्यानि लोट्लकारस्य वाक्यानि एव। अत्र लोट्लकारस्य प्रयोगः अस्ति। विधिलिङ्लकारे यथा सर्वे छात्राः उत्तीर्णतां लभेरन्, सर्वे छात्राः सत्यं भाषेरन् इत्यादि वाक्येषु विधिलिङ्लकारस्य प्रयोगः कृतः अस्ति। एतावत् पर्यन्तं वयं ज्ञातवन्तः यत् संस्कृतवाङ्मये केचन धातवः आत्मनेपदिनः सन्ति, केचन धातवः परस्मैपदिनः सन्ति, केचन धातवः उभयपदिनः अपि सन्ति। तेषां धातूनां विषये वयमद्य विस्तृतज्ञानं प्राप्स्यामः। पचति पचते, पठन्तु। पचति पचते। अनयोः यद्यपि रूपभेदः अस्ति किन्तु अर्थभेदः नास्ति। अन्यत् एकम् उदाहरणं पश्यामः। दण्डयति दण्डयते, पठन्तु। दण्डयति दण्डयते। अनयोः अपि यद्यपि रूपभेदः दृश्यते किन्तु अर्थभेदः कोऽपि नास्ति। इदानीं वयं कानिचन वाक्यानि पश्यामः। माता मधुरं खाद्यं पचति, माता मधुरं खाद्यं पचते। अनयोः वाक्ययोः कोऽपि अर्थभेदः नास्ति, किन्तु वाक्येषु क्वचित् पचति दृश्यते, क्वचित् पचते दृश्यते। तथैव आरक्षकः चोरान् दण्डयति, आरक्षकः चोरान् दण्डयते। अत्रापि तथैव अर्थभेदः नास्ति, किन्तु क्वचित् दण्डयति दृश्यते, क्वचित् दण्डयते इति दृश्यते। अतः वयम् एतत् जानीमः यत् यद्यपि उभयपदी धातुषु रूपभेदः दृश्यते किन्तु कोऽपि अर्थभेदः अनयोः नास्ति। पचति पचते, छोरयति छोरयते, यजति यजते इत्यादि उभयपदी लट लकार के रूप हैं। अभी आपने देखा ही होगा कि उभयपदी धातुओं के लट लकार के रूपों में क्या भेद होते हैं। इदानीं वयं कांश्चन अभ्यासान् कुर्मः। अहमत्र कानिचन क्रियापदानि लिखामि, तद्दृष्ट्वा भवन्तः वाक्यानि वदन्ति। यजति यजते, पचति पचते, करोति कुरुते। एतानि पदानि उपयुज्य कानिचन वाक्यानि वदन्ति वा? अस्तु, वदामः।
भवान् वदतु। पाचकः तण्डुलं पचति। पाचकः तण्डुलं पचते। मुनिः ध्यानं करोति। मुनिः ध्यानं कुरुते। यजमानः यजति। यजमानः यजते। एवमेव अन्यानि क्रियापदानि अपि भवन्ति। अहं तानि लिखामि, भवन्तः भिन्नवचनैः वाक्यानि रचयन्तु। चिनोति चिनुते। याचति याचते। जानाति जानीते। तनोति तनुते। एतावन्ति क्रियापदानि अहं लिखितवान्। एतानि क्रियापदानि उपयुज्य भवन्तः भिन्नभिन्नवचनैः वाक्यानि रचयन्तु। भवान् वदतु। सः व्याकरणं जानीते। सः व्याकरणं जानाति। वयं पुस्तकानि याचामः। वयं पुस्तकानि याचामहे। भवती पुष्पं चिनोति। भवती पुष्पं चिनुते। सज्जनाः परोपकारं कुर्वन्ति। सज्जनाः परोपकारं कुर्वते। त्वं जानासि। त्वं जानीषे। वयं विषयं जानीमः। वयं विषयं जानीमहे। उभयपदी लट लकार के रूप को कैसे प्रयोग करते हैं यह आपको विदित हो गया होगा। इदानीं वयम् आत्मनेपदी धातुषु लट् लकारं ज्ञातवन्तः। एवमेव लीट् लकारे अपि रूपाणि भवन्ति। अहं लिखामि, भवन्तः सावधानेन पश्यन्तु। करिष्यति करिष्यते। अनयोः यद्यपि रूपभेदः दृश्यते, अर्थभेदः पूर्ववत् अत्रापि नास्ति। एतादृशक्रियापदानां वाक्येषु कथं प्रयोगः इदानीं वयं पश्यामः। अहं सायंकाले अपि स्नानं करिष्यामि। तस्यैव वाक्यस्य आत्मनेपदम्। अहं सायंकाले अपि स्नानं करिष्ये। ज्ञास्यति ज्ञास्यते। अनयोः उदाहरणं पश्यामः। वयं संस्कृतस्य अध्ययनेन विज्ञानं ज्ञास्यामः। तस्यैव वाक्यस्य आत्मनेपदरूपं वयं संस्कृतस्य अध्ययनेन विज्ञानं ज्ञास्यामहे। एवमेव वयं लुट् लकारे एतादृशवाक्यानि ज्ञातवन्तः। अन्येषु लकारेषु अपि भिन्नभिन्नरूपाणि भिन्नभिन्नवाक्यानि भवन्ति। अस्य वयं किञ्चित् अभ्यासं कुर्मः। वाक्यानि वदन्ति वा? अस्तु, वदामः। मन्त्री मतं याचिष्यति। मन्त्री मतं याचिष्यते। मालाकारः पुष्पाणि याचिष्यति। मालाकारः पुष्पाणि याचिष्यते। उत्तमम्। वयं संस्कृतिं तनिष्यामः। वयं संस्कृतिं तनिष्यामहे। उत्तमम्। त्वं किं दास्यसि? त्वं किं दास्यसे? उत्तमम्। भवान् वदतु। आरक्षकः दुष्टान् दण्डयिष्यति। आरक्षकः दुष्टान् दण्डयिष्यते। ते धनं चोरयिष्यन्ति। ते धनं चोरयिष्यन्ते। बहु उत्तमम्। भवन्तः
लूट् लकारस्य विषये सम्यक् ज्ञानं प्राप्तवन्तः। करिष्यति, करिष्यते, चेष्यति, चेष्यते इत्यादि रूप उभयपति लृट् लकार के हैं। उभयपति लृट् लकार के रूप को कैसे प्रयोग किया जाता है इससे भी आप परिचित हो गए होंगे। इदानीं वयं लोट् लकारस्य विषये चिन्तयामः। अहं कानिचन रूपाणि लिखामि। पचतु पचताम, दंडयतु दंडयताम। वदन्तु। पचतु पचताम, दण्डयतु दण्डयताम। वाक्येषु एतेषां प्रयोगः कथं भवति इति वयं चिन्तयामः। भो पाचक, रुचिकरं खाद्यं पचतु। भो पाचक, रुचिकरं खाद्यं पचताम। तथैव दण्डयतु इत्यस्य भो आरक्षकाः चोरान् दण्डयन्तु। भो आरक्षकाः चोरान् दण्डयन्ताम्। एतादृशवाक्यानि भवन्तः अपि रचयितुम् अर्हन्ति। कानिचन वाक्यानि भवन्तः वदन्ति वा? अस्तु, वदामः। भवन्तः विषयं जानन्तु। भवन्तः विषयं जानन्ताम्। त्वं कार्यं कुरु। त्वं कार्यं कुरुष्व। उत्तमं। भवान् वदतु। त्वं वस्तु न चोरय। त्वं वस्तु न चोरयस्व। उत्तमम्। अहं न याचामि। अहं न याचै। भवती विज्ञानं जानातु। उत्तमम्। भवती विज्ञानं जानताम्। अहं पचामि। उत्तमं। भवान् वदतु। अहं पचै। बहु उत्तमं। लोट् लकारस्य विषये भवन्तः प्रवीणाः अभवन्। पचतु पचताम, छोरयतु छोरयताम, करोतु कुरुताम आदि रूप उभयपति लोट लकार के हैं। इस लकार के अन्य रूप कैसे होते हैं यह भी आपने देख लिया होगा। उभयपति लोट लकार के रूपों का प्रयोग कैसे किया जाता है इससे भी आप परिचित हो गए होंगे। इदानीं वयं लङ् लकारस्य विषये चिन्तयामः। अहं कानिचन रूपाणि लिखामि उभयपति धातूनां। अपचत, अपचत, अचोरयत, अचोरयत, अचिनोत, अचिनुत, अयाचत, अयाचत। एतेषां रूपाणां वाक्येषु कथं प्रयोगः भवति इति वयं पश्यामः। विवाहे पाचकः रुचिकरं खाद्यम् अपचत। विवाहे पाचकः रुचिकरं खाद्यम् अपचत। अन्यदेकं वाक्यं पश्यामः। अहं कदापि न अचोरयम्। अहं कदापि न अचोरय। एतादृशवाक्यानि भवन्तः वक्तुम् अपि अर्हन्ति। वदन्ति वा? अस्तु, वदामः।
भवती आरम्भं करोतु। सः चोरम् अदण्डयत्। सः चोरम् अदण्डयत। मुख्यमंत्री सचिवम् अचिनोत्। मुख्यमंत्री सचिवम् अचिनुत। दुष्टाः गाः अचोरयन्। दुष्टाः गाः अचोरयन्त। अहं तम् अजानाम्। अहं तम् अजाने। दरिद्राः धनम् अयाचन्। दरिद्राः धनम् अयाचन्त। सः सत्कार्यम् अकरोत्। सः सत्कार्यम् अकुरुत। उत्तमं। भवन्तः इदानीं लङ् लकारस्य विषये पूर्णज्ञानं प्राप्तवन्तः, इत्युक्ते निपुणाः अभवन्, सर्वत्र प्रयोगं कर्तुम् अर्हन्ति। अपचत, अपचता, अचिनोत, अचिनूत, अयाचत, अयाचता इत्यादि रूप उभयपति लंग लकार के हैं। अब तक आपने देखा होगा कि लंग लकार के रूप कैसे होते हैं और उन रूपों का प्रयोग कैसे किया जाता है। विधिलिंग लकारस्य रूपाणि तु जानीयात्, जानीत, कुर्यात्, कुर्वीत इत्येवं प्रकारेण भवन्ति। व्यवहारे तु विधिलिंग स्थाने लोट् लकारस्य प्रयोगः क्रियते। इत्यतः विधिलिंग लकारस्य विषये अधिककथनं न क्रियते। कुर्यात्, कुर्वीत, याचेत, याचेत, पचेत, पचेत इत्यादि रूप उभयपति विधिलिंग लकार के होते हैं। व्यवहार में सामान्यतः विधिलिंग लकार के स्थान पर लोट लकार का प्रयोग किया जाता है, इसलिए यहाँ पर इसका अधिक विवरण नहीं दिया गया है। वयम् इदानीम् एकं सुभाषितं शृणुमः। असहाय पुमानेकः कार्यान्तं नाधिगच्छति। असहाय पुमानेकः कार्यान्तं नाधिगच्छति। तुषेणापि विनिर्मुक्तः तण्डुलो न प्ररोहति। तुषेणापि विनिर्मुक्तः तण्डुलो न प्ररोहति। असहाय पुमानेकः कार्यान्तं नाधिगच्छति। तुषेणापि विनिर्मुक्तः तण्डुलो न प्ररोहति। तण्डुलो न प्ररोहति। अस्य सुभाषितस्य अर्थः एवमस्ति। पुरुषः यावान् वा समर्थः भवतु कस्यापि साहाय्यं विना सः कार्यान्तं गन्तुं न शक्नोति। अर्थात् कस्यापि कार्यस्य परिसमाप्तिनिमित्तं कस्यापि पुरुषस्य आवश्यकता वर्तते एव। यथा तुषविहीनः तण्डुलः सस्यस्य उत्पत्तौ समर्थः न भवति, अर्थात् अंकुर उद्गमार्थं तण्डुलस्य तुषस्य अपेक्षा वर्तते एव। सुभाषित का अर्थ: संसार में कोई असहाय पुरुष किसी की सहायता के बिना कोई भी कार्य नहीं कर सकता, अर्थात किसी भी कार्य की समाप्ति के लिए उसको अवश्य किसी की सहायता चाहिए। वैसे ही तुषाविहीन धान्य शस्य उत्पादन करने में समर्थ नहीं होता, अर्थात अंकुर की उत्पत्ति के लिए धान में तुष का होना जरूरी है। वयम् इदानीम् एकां कथां शृणुमः। पूर्वं मिथिलाञ्चलस्य मध्यभागे कौशिकी नदी प्रवहति स्म। तेषु दिनेषु कौशिक्याः जलौघकारणात् केचन ग्रामाः जनशून्याः अभवन्। बह्व्यः आम्रवाटिकाः शुष्काः
सस्यक्षेत्राणि सैकतमयानि च जातानि सर्वे धनाढ्याः निर्धनाश्च गृहाणि परित्यज्य अन्यत्र पलायन्त कस्मिंश्चित् ग्रामे कश्चन वृद्धः कृषकः आसीत् तस्य कुटुम्बजनाः अपि कष्टम् अनुभूतवन्तः ते तु ग्रामं त्यक्तुम् इच्छन्ति स्म एकस्मिन् दिने प्रातःकाले एषः वृद्धः शौचार्थं ग्रामात् बहिर्गतः ग्रामस्य तस्मिन् भागे कौशिक्याः जलौघकारणात् एका आम्रवाटिका शुष्का आसीत् तस्याम् आम्रवाटिकायां पूर्वं ये शतशः वृक्षाः आसन् ते सर्वे अपि वृक्षाः शुष्काः आसन् ते च वृक्षाः कालक्रमेण शाखाविहीनाः त्वक्विहीनाश्च अभवन् तेन वृद्धेन दृष्टं यत् एकस्मिन् पत्रविहीने शुष्के शाखाविहीने अपि वृक्षे एकः काकः उपविश्य शब्दायते एतत् अवलोक्य वृद्धः उपविश्य हस्ताभ्यां स्वशिरः अवलम्ब्य चिन्तितवान् समग्रमेव आम्र उद्यानं शुष्कं जातं वृक्षाणां शाखाः पर्णानि च विलुप्तानि किन्तु अयं काकः अद्यापि वृक्षमेतं परित्यज्य अन्यत्र न गतः किं वयं काकादपि अधमाः जाताः यत्र बाल्यादिकं यापितं यौवनसुखम् अनुभूतं तत् जन्मस्थानं किं वयं परित्यजेम इति एवं चिन्तयन् असौ वृद्धः ग्रामपरित्यागचिन्तनं त्यक्तवान् पुत्रान् पौत्रांश्च उपदिष्टवान् पश्यत पक्षिणः अपि महत्कष्टम् अनुभूय अपि जन्मस्थानं परित्यज्य अन्यत्र गन्तुं न इच्छन्ति वयं तु मानवाः सन्तः पशुपक्षिभ्यः श्रेष्ठाः स्मः अतः ग्रामपरित्यागस्य विचारः उपेक्षणीयः सुखं दुःखं वा प्राप्येत चेदपि जीवनं तु अत्रैव यापनीयं जन्मस्थानं तु अत्याज्यमेव इति अनन्तरं तस्मिन् ग्रामे महताश्रमेण स्वजीविकां सञ्चाल्य कृषिकार्यं सम्यक्तया सम्पाद्य सः वृद्धः कृषकः पुनः धनाढ्यः सन् महत्सुखम् अनुभूतवान् कालक्रमेण कौशिक्याः जलौघपीडा अपि अपगता कथायाः अर्थं भवन्तः ज्ञातवन्तः खलु आम् ज्ञातवन्तः धन्यवादः नमो नमः नमो नमः। इसी के साथ यह पाठ यहीं समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।